नत्वा सरस्वतीं देवीं सुतां गणयां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदी। श्रीगुरुभ्यो नमः। श्रीगणेशाय नमः। सरस्वत्यै नमः। पाणिनये नमः। अथ षड्लिङ्गेषु अजन्तपुल्लिङ्गः। मूलपाठः। अर्थवद धातुर प्रत्ययः प्रातिपदिकम्। है गल्ती भयो भने केवल हात उठाउनेलाई हल्ला नगर्ने, केवल हात उठाउने। मैले कहीँ गल्ती भने टक्क हात उठाउने। अर्थवद धातुर प्रत्ययः प्रातिपदिकम्। धातुं प्रत्ययं प्रत्ययान्तं च वर्जयित्वा अर्थवत् शब्दस्वरूपं प्रातिपदिकसंज्ञं स्यात्। कृत्तद्धित समासाश्च। कृत्तद्धितान्तो समासाश्च तथा स्युः। स्वौजसमौच्छष्टाभ्यां भिस् ङेभ्यां व्यस् ङसिभ्यां व्यस् ङसिभ्यां व्यस् ङसोसां ङस्सु। सु औजस् इति प्रथमा, अम् औच्छस् इति द्वितीया, टाभ्यां भिस् इति तृतीया, ङेभ्यां व्यस् इति चतुर्थी, ङसिभ्यां व्यस् इति पञ्चमी, ङस् ओस् आम् इति षष्ठी, ङि उस्सुप् इति सप्तमी। ञा प्रातिपदिकात् प्रत्ययः परश्च। ञन्तादावन्तात् प्रातिपदिकाच्च परे स्वादयः प्रत्ययाः स्युः। सुपः। सुपस्त्रीणि त्रीणि वचनान्येकश एकवचन द्विवचन बहुवचन संज्ञानि स्युः। द्वैकयोर्द्विवचनैकवचने द्वित्वैकत्वयोरेतेस्तः विरामो वसानं। वर्णानाम् अभाववसानसंज्ञः स्यात्। ऋत्वविसर्गौ रामः। स्वरूपाणामेकशेष एकविभक्तौ। एकविभक्तौ यानि स्वरूपाण्येव दृष्टानि तेषामेक एव शिष्यते। प्रथमयोः पूर्वसवर्णः। अकः प्रथमा द्वितीययोः रचि पूर्वसवर्ण दीर्घ एकादेशः स्यात् इति प्राप्ते। नादिचि आदिचि न पूर्वसवर्ण दीर्घः वृद्धिरेचि रामौ। बहुषु बहुवचनं। बहुत्वविवक्षायां बहुवचनं स्यात्। चुटु चुटु प्रत्ययाद्यौ चुटु इतौ स्तः विभक्तिश्च। सुप्तिङौ विभक्तिसंज्ञौ स्तः न विभक्तौ तुस्माः। विभक्तिस्थास्तवर्गसमान्येतः इति शस्यनेत्वं रामः। एकवचनं सम्बुद्धिः। सम्बोधने प्रथमाया एकवचनं सम्बुद्धिसंज्ञं स्यात्। यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गम्। यः प्रत्ययो यस्मात् क्रियते तदादि शब्दस्वरूपं तस्मिन् अङ्गं स्यात्। एङ् ह्रस्वात् सम्बुद्धेः। एङन्तात् ह्रस्वन्तात् चाङ्गात् धल्लुप्यते सम्बुद्धेश्चेत्। हे राम हे रामौ हे रामः। अमि पूर्वः अकुम्यचि पूर्वरूपमेकादेशः रामं रामौ। लसकवत् तद्धिते। तद्धितवर्ज प्रत्ययाद्य लसकवर्ग इतः स्युः। तस्मात् छसो नः पुंसि। पूर्वसवर्ण दीर्घात् परो यः शसः शस्तस्य नः स्यात् पुंसि। अट्कुप्वं नुं व्यवायेपि। अट् कवर्गः पवर्गः आङ् नुम् एतैर्व्यस्तैर् यथासम्भवं मिलितैश्च व्यवधानेपि रसाभ्यां परस्य नस्य नः समानपदे इति प्राप्ते। पदान्तस्य नस्य णो न रामान् टाङसिङसा मीनाच्याः। अदन्तात् टादिना मीनादयः स्युः। णत्वं रामेण। सुपि च ञयादौ सुपि अतोङ्गस्य दीर्घः रामाभ्याम् अतोभिच अयेस् अनेकाल् सर्वस्य रामैः। ङेर्यः अतोङ्गात् परस्य ङेर्यादेशः। स्थानिवदादेशो नल्विधौ। आदेशः स्थानिवत्स्यान् न तु स्था ञलाश्रयविधौ इति स्थानिवत्वात् सुपि चेति दीर्घः रामाय रामाभ्याम्। बहुवचने झल्येत्। झलादौ बहुवचने सुप्यतोङ्गस्य कारः रामेभ्यः। सुपि किं पचध्वं वावसाने। अवसाने झलां चरु रामात् रामात्। रामाभ्यां रामेभ्यः रामस्य। ओषि च अतोङ्गस्य कारः रामयोः। ह्रस्वनद्यापो नुट्। ह्रस्वान्तान् नद्यन्तात् दावन्तात् चाङ्गात् परश्यामो नुडागमः नामी। अजन्ताङ्गस्य दीर्घः रामाणां रामे रामयोः। सुपि एत्वे कृते आदेश प्रत्यययोः। इडकुभ्यां परस्य पदान्तस्य देशस्य प्रत्ययावयवश्च यः शस्तस्य मूर्धन्यादेशः ईषद् विवृतस्य शस्य तादृशैव स रामेषु। तादृशैव सः रामेषु। एवं कृष्णादयोप्यदन्ताः। सर्वादीनि सर्वनामानि। सर्व विश्व उभ उभय डतर डतम अन्य अन्यतर इतरत्व नेम समश्रीम पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम संज्ञायां स्वमज्ञाति धनाख्यायाम् अन्तरं बहिर्योगोपसंज्ञानयोः त्यत् तद् यद् एतद् इदम् अदस् एक द्वि युष्मद् अस्मद् भवतु किं। जसहसि अदन्तात् सर्वनाम्नो जसहसि स्यात्। अनेकाल्त्वात् सर्वादेशः सर्वे। सर्वनाम्नः स्मै अतः सर्वनाम्नो ज्ञेयस्मै सर्वस्मै।
नसिंह्योः स्मात्स्मिनौ अतः सर्वनाम्न एतयोरेतौ स्तः सर्वस्मात् आमि सर्वनाम्नः सुट् अवरणान्तात् परस्य सर्वनाम्नो विहितस्यामः सुडागमः यत्त्वसत्त्वे सर्वेषां सर्वस्मिन् शेषं रामवत्। एवं विश्वादयोप्यदन्ताः उभशब्दो नित्यं द्विवचनान्त उभौ उभाभ्याम् उभयोः तस्यैः पाठोपदर्थः उभयशब्दस्य द्विवचनं नास्ति उभयः उभये उभयम् उभयान् उभयेन उभयैः उभयस्मै उभयेभ्यः उभयस्मात् उभयेभ्यः उभयस्य उभयेषाम् उभयस्मिन् उभयेषु डतरडतमो प्रत्ययो प्रत्ययग्रहणे तदन्तग्रहणमिति तदन्तग्राह्यः नेम इत्यर्थे समः सर्वपर्यायस्तुल्यपर्यायस्तु न यथासङ्ख्यमनुदेशसमानामिति ज्ञापकात् पूर्वपरावरदक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् एतेषां व्यवस्थायाम् असंज्ञायां च सर्वनामसंज्ञागणसूत्रात् सर्वत्र या प्राप्ता सा जसीवा स्यात् पूर्वे पूर्वाः असंज्ञायां किम् उत्तराकुरवः स्वाविधेयापेक्षा वधिनियमो व्यवस्था व्यवस्थायां किं दक्षिणाघातकाः कुशला इत्यर्थः समज्ञातिधनाख्यायां ज्ञातिधनान्यवाचिनः स्वशब्दस्य प्राप्ता संज्ञा जसीवा स्वे स्वाहा आत्मीयाः आत्मानेति वा ज्ञातिधनवाचिनस्तु स्वाहा ज्ञातयोऽर्थः वा अन्तरं बहिर्योगोपसंज्ञानयोः बाह्ये परिधानीये चार्थेन्तर शब्दस्य प्राप्ता संज्ञा जसीवा अंतरे अंतरा वा गृहाः बाह्या इत्यर्थः अंतरे अंतरा वा साटका परिधानीया इत्यर्थः पूर्वादिभ्यो नवभ्यो वा एभ्यो ङसिङ्योः स्मात् स्मिनौ वास्तः पूर्वस्मात् पूर्वात् पूर्वस्मिन् पूर्वे एवं परादिना शेषं सर्ववत् प्रथम चरम तयाल पार्थ कतिपय नेमाश्च एते जसि उक्त संज्ञावास्युः प्रथमे प्रथमाः तयः प्रत्ययः द्वितये द्वितयाः शेषं रामवत् नेमे नेमाः शेषं सर्ववत् तीयस्य ङित्सु वा द्वितीयस्मै द्वितीयायेत्यादि एवं तृतीयः निर्जरः जराया जरसन्यतरस्याम् अजादौ विभक्तौ पदाङ्गाधिकारे तस्य च तदन्तस्य च नींद्र लाग्यो क्या गरेर पूरे ड्याममै तस्य च तदन्तस्य च निर्दिश्यमानस्य देशा भवन्ति एकदेशविकृतमनन्यवत् इति जरशब्दस्य जरस् निर्जरसौ निर्जरस इत्यादि पक्षे हलादौ च रामवत् विश्वपाः दीर्घाज्जसि च दीर्घाज्जसि इचि च परे पूर्वसवर्ण दीर्घो न स्यात् विश्वपौ विश्वपाः हे विश्वपाः विश्वपां विश्वपौ सुड नपुंसकस्य स्वादिपञ्चवचनानि सर्वनामस्थानसंज्ञानि स्यूरक्लीबस्य स्वादिस्व सर्वनामस्थाने कप्रत्ययावधिषु स्वादिस्व सर्वनामस्थानेषु पूर्वं पदं स्यात् यथैवं यादिस्व जादिषु च कप्रत्ययावधिषु स्वादिषु सर्वनामस्थानेषु पूर्वं भसंज्ञं स्यात् आ कडारादिका संज्ञा इत ऊर्ध्वं कडारा कर्मधारय इत्यतः प्रागेकस्यैव संज्ञा ज्ञेया या परानवकाशा च आतो धातुः आकारान्तो यो धातुस्तदन्तस्य भस्याङ्गस्य लोपः अलोन्त्यस्य विश्वपः विश्वपा विश्वपाभ्याम् इत्यादि एवं शङ्खदमादयः धातोः किम् आहान् हरिः हरि जसि च ह्रस्वान्तस्याङ्गस्य गुणः हरयः ह्रस्वस्य गुणः सम्बुद्धौ हे हरे हरिं हरि हरीन् शेषो घ्यसखि शेष इति स्पष्टार्थं ह्रस्वो या विदितौ तदन्तं सखिवर्जं घीसंज्ञम् आङ्गो नास्त्रियां गेहे परस्याङ्गो न स्यादस्त्रियाम् आङ्गिति ता संज्ञा हरिणा हरिभ्यां हरिभिः घेर्ङीति घीसंज्ञस्य ङीतिषुपि गुणः हरये हरिभ्यां हरिभ्यः ङसिङसौश्च एङो ङसिङसुरति पूर्वरूपम् एकादेशः हरे हर्योः हरिणाम् अच्च घेहे इदुभ्यामुत्तरस्य ङेरौ घेरच्च हरौ हरिषु एवं कव्यादयः अनंसौ सख्युरङ्गस्यानङादेशो सम्बुद्धौसौ अलोन्त्यात् पूर्व उपधा अन्त्यादलः पूर्ववर्णः उपधासंज्ञः सर्वनामस्थाने च सम्बुद्धौ नान्तस्य उपधाया दीर्घौ सम्बुद्धौ सर्वनामस्थाने अप्रिक्त एकाल प्रत्ययः सुप्रिक्तसंज्ञः स्यात् हल्ङ्याभ्य दीर्घात् श्रुतिस्य प्रिक्तं हल् हलन्तात् परं दीर्घौ यौ ज्ञापौ तदन्ताच्च परं श्रुतिसिद्धे तदप्रिक्तं हल् लुप्यते न लोपः प्रातिपदिकान्तस्य प्रातिपदिकसंज्ञकं यत्पदं तदन्तस्य नस्य लोपः सखा सख्युरसम्बुद्धौ सख्युरङ्गात् परं सम्बुद्धिवर्जं सर्वनामस्थानं णिद्वत् स्यात् अचौ इणीति अदन्ताङ्गस्य वृद्धिर् णीति च परे सखायौ सखायः हे सखे सखायं सखायौ सखीन् सख्या सख्ये ख्यत्यात् परस्य
खीति शब्दाभ्यां कृतयणादेशाभ्यां परस्य ङसि ङसोरत उः सख्युः औत् इतः परस्य ङेरौत् सख्यौ शेषं हरिवत् पतिः समास एव घिसंज्ञः पत्युः पत्यौ समासे तु भू पतिः समास एव घिसंज्ञः पत्युः पत्यौ समासे तु भूपतये छैन ठिकै छ नि हरिवत् पतिः समास एव घिसंज्ञः पत्युः पत्यौ शेषं हरिवत् समासे तु भूपतये कति शब्दो नित्यं बहुवचनान्तः बहुगण वतुडति संख्या डति च डत्यन्ता संख्या षट् संज्ञा स्यात् षड्भ्यो लुक् जस्ससोः प्रत्ययस्य लुक् स्लु लुपः लुक्स् लुलुप् शब्दैः कृतं प्रत्ययादर्शनं प्रमात् तत्तत्संज्ञं स्यात् प्रत्ययलोपे प्रत्ययलक्षणं प्रत्यये लुप्ते तदाश्रितं कार्यं स्यात् इति जसि चेति गुणे प्राप्ते न लुमताङ्गस्य लुमता शब्देन लुप्ते तन्निमित्त मंग कार्यं न स्यात् कति कतिभिः कतिभ्यः कतीनां कतिषु युष्मदस्मत् षट् संज्ञकाः त्रिषु स्वरूपाः त्रिशब्दो नित्यं बहुवचनान्तः त्रयः त्रीन् त्रिभिः त्रिभ्यः त्रेस्त्रयः त्रिशब्दस्य त्रयादेशः स्यादामि त्रयाणां त्रिषु गौणत्वेपि प्रियत्रयाणां त्यदादिनामः येषामकारो विभक्तौ द्विपर्यन्ता न वेवेष्टि द्वौ द्वाभ्यां द्वयोः पातिलोकमिति पपीः सूर्यः दीर्घाज्जसि च पप्यौ पप्यः ये पपीः पपिं पपिन् पप्या पपिभ्यां पपिभिः पप्ये पपिभ्यः पप्यः पप्योः दीर्घत्वान् न नुट् पप्यां ङौतु सवर्ण दीर्घः पपी पप्योः पपीषु एवं वातप्रम्यादयः बह्व्यः श्रेयस्य यस्य स बहुश्रेयसी युस्त्राख्यौ नदी इदुदन्तौ नित्ये स्त्रीलिङ्गौ नदीसंज्ञौ स्तः प्रथमलिङ्गग्रहणं च पूर्वं स्त्राख्यस्योपसर्जनत्वेपि नदीत्वं वक्तव्यमित्यर्थः अम्बार्थनद्योर् ह्रस्वः सम्बुद्धो हे बहुश्रेयसी आण्नद्याः नद्यन्तात् परेषां नीतामाडागमः आटश्च आटोचि परे वृद्धिरेकादेशः बहुश्रेयस्ये बहुश्रेयस्याः बहुश्रेयसीनां ङेरां नद्यां नीभ्यः नद्यन्ता दावन्तान् निशब्दाच्च परस्य ङेरां बहुश्रेयस्यां शेषं पपिवत् अङ्यन्तत्वान्न सुलोभः अतिलक्ष्मीः शेषं बहुश्रेयसीवत् प्रधीः अचिष्णु धातु भ्रुवां द्वोर्यङुअङौ स्नु प्रत्ययान्तस्य वर्णो वर्णान्तस्य धातोर्भ्रु इत्यस्य चाङ्गस्य ङुअङौस्तो जादौ प्रत्यये परे इति प्राप्ते एरनिकाचो संयोगपूर्वस्य धात्ववयवपूर्वो न भवति य इवर्णस्तदन्तो यो धातुस्तदन्तस्य नेकाचुङ्गस्य यणजादौ प्रत्यये प्रद्यौ प्रद्यः प्रद्यं प्रद्यौ प्रद्यः प्रद्धि शेषं पपिवत् एवं ग्रामणि ङौतु ग्रामण्याम् अनेकाचः किं निः नियौ नियः अमिषसि च परत्वादेयं नियं ङेरां नियाम् असंयोगपूर्वस्य किं सुश्रियौ यवक्रियौ गतिश्च प्रादयः क्रियायोगे गतिसंज्ञासु गतिकारकेतर पूर्वपदस्य यण् नेष्यते शुद्धधियो न भूसुधियोः एतयोरचि सुफि यण् सुधियो सुधिय इत्यादि सुखमिच्छति इति सुखी सुति सुख्यौ सुत्यौ सुख्युः सुत्युः शेषं प्रधिवत् शम्भुर्हरिवत् एवं भान्वादयः त्रिज्वत् क्रोष्टु असंबुद्धो सर्वनाम स्थाने परे क्रोष्टु शब्द स्थाने क्रोष्ट्री शब्द प्रयोक्तव्य इत्यर्थः ऋतोङ्गी सर्वनाम स्थानयो ऋतोङ्गस्य गुणो ङौ सर्वनाम स्थाने च इति प्राप्ते ऋदुसन स्फुरदंसो नेयसां च ऋदन्त नाम सनसादिनां चानङ्ख्याद सम्बुद्धौसौ अप्त्रिन्त्रिच स्वश्री नप्त्री नेष्ट्री त्वष्ट्री छत्री होत्री पोत्री प्रशास्त्रीनाम् अवादीनाम् अपधाय दीर्घो सम्बुद्धौ सर्वनाम स्थाने क्रोष्टा क्रोष्टारौ क्रोष्टारः क्रोष्टून् विभाषा तृतीयादिष्वचि अजादिषु तृतीयादिषु क्रोष्टुर्वा त्रिज्वत् क्रोष्ट्रा क्रोष्ट्रे ऋत उत् ऋतो ङसिङसोरति उदेकादेशः रपरः रात्सस्य रेफात् संयोगान्तस्य सस्यैव लोपो नान्यस्य रस्य विसर्गः क्रोष्टुः क्रोष्ट्रोः नुमच्चिरत्रिज्वद्भावेभ्यो नुट् पूर्वविप्रतिषेधेन क्रोष्टूनां क्रोष्टरि पक्षे हलादौ च सम्भुवत् हुः हुह्वौ हुह्वः हुहुम् इत्यादि अतिचमु शब्दे तु नदीकार्यं विशेषः हे अतिचमु अतिचम वै अतिचम्वाः अतिचमूनां खलपूः ओह सुपि धात्ववयव संयोग पूर्वो न भवति य उ वर्णस् तदन्तो यो धातुस् तदन्तस्य अनेकाचङ्गस्य यण स्यादचि सुपि खलप्पौ खलप्वः एवं सुल्वादयः स्वभूः स्वभुवौ स्वभुवः वर्षाभूः वर्षाभुवश्च अस्य यण स्यादचि वर्षाभव इत्यादि दृङ्भूः
दृङ्कर पुनः पूर्वस्य भुवो यण वक्तव्यः दृङ्भौ एवं करभूः धाता हे धातः धातारौ धातारः रिवर्णान् नशणत्वं वाच्यं धातॄणाम् एवं नप्त्रादयः नप्त्रादिग्रहणं व्युत्पत्तिपक्षे नियमार्थं तेनेह न पिता पितरौ पितरः पितरं शेषं धातृवत् एवं जामात्रादयः नानरौ नृ च अस्य नामी वा दीर्घः नृणां नृणां गोतोणित् ओकारात् विहितं सर्वनामस्थानम् अणिद्वत् गौः गावौ गावः औतों ससोः औतों ससो रचि आकार एकादेशः गां गावौ गाः गवा गवे गोः इत्यादि रायो हलि अस्याकारादेशो हलि विभक्तो राह रायो रायः राभ्याम् इत्यादि ग्लौः ग्लावौ ग्लावः ग्लौभ्याम् इत्यादि इति अजन्त पुल्लिङ्गाः। ओम पाणिनये नमः। तिमीहरूले कहिले दीक्षान्त कहिले भन्ने यसरी? जय हो। ओम श्री गुरुभ्यो नमः।